ஸ்ரீஹரி எவ்வளோ தடங்கள் வருது பாகவத் பாராயணம் பண்ணும்போது. சதுரடி கேமரா இவ்வளோ ஃபால்ட்டு பண்ணுது. எத்தனை தடவை 7 நிமிஷம் 10 நிமிஷம் இது போல் தடங்களாகி அதெல்லாம் ஒன்றா ஜாயின் பண்ணி மெர்ஜி பண்ணி தான் போட வேண்டியது. அடிக்கடி ஆஃப் ஆகிடுது கேமரா. அது வாங்கி கொடுக்கலாம், நல்ல இடத்துல வாங்கி கொடுக்கல போகுது. ஏன்னா ஃபோன் இந்த மாதிரி அடிக்கடி தடங்கள் ஆகுது. ஃபோன் வாங்கும்போது அது ஒரு சரி விடு. அதனால் இதெல்லாம் சந்தோஷமாக கிடைக்கணும். எவ்வளோ தடங்கள் பண்ணு இந்த பாகவதத்துக்கு. ராமா ராமா நிறைய தடங்கள் வருது பாகவதம் படிக்கிறது பாராயணம் பண்ணுறது. ராம ராம ராமா அதே குணம் சத்தியா ஸ்ரீ சுகவாச்ச இது வைரோச்சன வாக்கியம் தர்மயுக்தம். அதாவது 19வது அத்தியாயம். அதே குணம் சத்தியா ஸ்ரீ சுகவாச்ச இது வைரோச்சன வாக்கியம் தர்மயுக்தம் சசுந்தரம் தசம்ய பகவான் பிரீதः பிரதினந்தியேதம் அப்ரவீத். श्री भगवाच वसैदवैजनदेव सुंदरतम सुलोचितम धर्मयुतम यशस्करम यस्य प्रमाण प्रगवः सांबराय पितामह कुलवृत्त प्रशान्तः अह्येदस्मिन् कुले कश्चन निसत्त्व कृपण पुमान् प्रत्याख्यात प्रतिश्रुत्यो वादाद त्वजातये न सन्तिह्येत द्विदे चातिनातितः परामुखाय त्वाम् अणस्विनो नृपाः युष्मत्कुले यत्यसामलेन प्रसाद उद्बादि यतोडपक्के यदो जादो हिरण्याक्ष शरण्य हिमामहिं प्रतिवीरं दिग्विजय नाविन्दत कदायुधः यं निजत्य कृष्णेन विष्णुः स्मोत्तार आगतं आत्मानं जैनं मेलः तत्वेद्यं भूजानुस्मरन् यशाम्य तत्पदं प्रातः हिरण्यकशिपुप्रा अन्तुप्रात्रहणं कृत्वा जहाम विनयं हरे अमायान्तं समालोक्य सोलबाणीं कृतान्तवत् चिन्तयामास कालक्ष्म विष्णुमाया विनम्बरः यदो यदो अहं तत्रतासौ नृत्य प्राण मृदामिव अदो अहमस्य हृदय प्रवेक्ष्यामि पराक्तरसः एवं स निश्चित्य गिरिवो शरीरम् आदावदो निर्विविशे असुरेन्द्र स्वसानिरान्तर्हृते सूक्ष्मदेहस्तत्प्राणतन्त्रेण विविघ्नचेताः सदन्निखेतं सुपरिमृश्य शून्यम् अपश्यमाणः कुपितो ननाद क्ष्मां त्यां दशकं विवरन् समुद्रं विष्णुं विचिन्वन् न ततस्य वीरः आवश्यनिधि होवाच मयान्विष्टमिदं जगत् प्रातः मे गतो नूनं यदो नावर्तते पुमान् हैराणबन्त यदावनं मृत्योरिह देहिनाम् अज्ञानप्रभो मञ्जुर् अहमानो उपब्रह्मितः पिता प्रसादपुत्रस्ते पुत्रस्ते तत्त्वन्त जगत्सलः सोमाय त्वजलिङ्गेभ्यः देवेभ्यः ददात् स याचतः भवान् आचरितान् धर्मान् आस्थितो प्रथमेतिभिः ब्राह्मणैः पूर्वजैः सूर्ये अन्यश्चोत्तमकृतिभिः तस्मात् त्वत्तमहिमीषत् प्रणय अहम वरदर्शभात् पदानि त्रीणि तैत्येन्द्र संविधानि पदा मम नान्यते कामये दासन वदान्यात् जगदीश्वरात् नयन प्राप्नोति वै विद्वान् यावदत्त प्रतिग्रहः बलिर्वाच अहो ब्राह्मणदायाद वासस्ते वृत्तसम्मदाः त्वं बालबालशमधिः स्वार्थं प्रत्यबुधो यदा मां वचोभिः समारत्य लोकानाम् एकमीश्वरम् अदत्रयं वणिदेयो अबुद्धिमान् त्रिपदाशुषम् न भवान् माम् उपव्रज्य भूयो याचितुमर्हति तस्मात् वृत्तिकरीं भूमिं बडो कामं प्रदिच्छ मे। श्री भगवानुवाच यावन्त विषय भ्रष्टस्त्रैलोक्यम् अजितेन्द्रियं न शक्नुवन्ति ते सर्वः प्रतिपूरयितुं च भर्तृभिः प्रभैरसन्तुष्टो देवेनापि न पूज्यते नववर्ष समेतेन सप्तत्विप बले चय सप्तत्विपाधिपतयो नृपः वैन्यकयादयः अर्थिकामिर्कदा नान्तं तृष्णाय इति न श्रुतं यदृच्छोपपन्नेन सन्तुष्टो वर्तते सुखम् असन्तुष्टस्त्रिभिर्लोकैर् अजितात्मोपसादितैः पुंसायम संस्कृते हेतुः असन्तुष्टो अर्थकामयोः यदृच्छोपपन्नेन सन्तोषो मुक्तये स्मृतः यदृच्छालाभदुष्टस्य तेज विप्रस्य वर्तते तत्प्रसाम्य असन्तोषात् अम्बसेव आशुशुक्षणि तस्मात् त्रीणि पदान् जैव वृणेत्वत् वरदर्शभात् एतावदैव सिद्धः वित्तम यावत् प्रयोजनं शिशुवाच इत्युक्तत्सहसन्नाः वाञ्छादः प्रतिगृह्यताम् आमनाय मह्यं तादं चक्रः जलपाजलम विष्णवे क्ष्मां ततोऽस्यन्तम् उषणा आश्रयस्परम् जानन् चिकीर्षितं विष्णुः शिष्यं प्राह पीताम्बरः शुक्रवाच एष वैरोचने साक्षात् भगवान् विष्णुरव्यः कश्यप तदितिर्जातो
देवानां कार्यसाधकः प्रतिश्रुतं त्वयि तस्मै यत्यतनत्तम् अजानता न साधमन्यते इत्यानं महान् उपगतो अनयः एष ते स्थानमैश्वर्यं श्रियं देशे यशस्वतं दास्यत्याचित्य सखाय मायामानवगारिः त्रिभिः क्रमैर्मां लोकान् विश्वगाय क्रमिष्यति सर्वस्वं विष्णवे तत्त्वा मूढमत्तिष्यसे कथं क्रमदोगां पदैकेन तृतीयेन दिवं विभोः कंचकायेन महदा दाति यस्य कुतो गतिः दृष्टं ते नरके मन्ये प्रदादु प्रतिश्रुतस्य यो अनिशः प्रतिपादयितुं भवान् न तद्दानं प्रशंसन्ति येन वृत्तिर्विपद्यते दानं यक्षस्तव कर्म लोहे वृत्तिमदो यतः धर्माय यशसे अर्थाय कामाय स्वजनाय च पंचदा विभजन वित्तम इहामुत्र च मोदते अत्रापि बहुर्षैर्गीतं शृणु मे असुरत् सत्यममेति यत् प्रोक्तं नान्यत् सत्यममेति यत् प्रोक्तं यन्नेत्याहानृतं इदत् सत्यं पुष्पफलं चित्यात् आत्मवृक्षस्य गीयते वृक्षा जीवति तन्न स्यात् अनृतम् अमूलमात्मनः तद्यथा वृक्षवन्मनः शुष्यत् उत्पत्तत् शुष्यत् यत्वर्तते अचिरात् एव नष्टानृत सत्य आत्मा शुष्यन्न संशयः पराकृक्तम् अपूर्णं वा अक्षरं यत् ततोमिति यत् किञ्चितोमिति ब्रूयात् तेन ऋच्येत वै पुमान् वृक्षवे सर्वं कुर्वन्नालं कामेन चात्मने अतिदत्तपूर्वम् अप्यात्मं पञ्चनेत्यान्तृतं वचः सर्वं नेत्यान्तृतं ब्रूयात् स दुष्कृतिः ससृमृतः स्त्रीषु नर्मविवाहे च वृत्त्यर्थे ब्राह्मणसङ्कटे वो ब्राह्मणार्थे हिंसायान्तृतं स्यात् जुगुप्सितं श्री हरि नमः शर्मः गोविगा जीवनस्मरणं गोविन्द गोविन्द आदविंशत्ययः श्रीशुगोवाच बलिर्येवं गृहपतिः कुलाचार्येण भाषितः दुष्टिमुत्ताषणां राजन् उवाचापहितो गुरुं बलिर्वाच सत्यं भगवता प्रोक्तं धर्मायम गृहमेदिनाम् अर्थं कामं यशो वृत्तिं न बाधेत कस्यचित् अचः वित्तलोभेन प्रत्याशक्षे कथं तुजं प्रतिश्रुत्य तथा मिति प्राह्राति इदवो यदा नह्य सत्यात् फलो अधर्म इति होवाच भूरियम सर्वं सोढमलं मन्ये हृदे अधिकपरम्परारं नाहं विभवे निरयान्नादन्यात् असुवर्णवात् स्थानस्यवनान् मृत्योर्यदा विप्रप्रलम्बनात् यद्यद्दास्यति लोकेऽस्मिन् सम्भरेदं धनाधिकं तस्य त्याग निमित्तं किं विप्रसृष्यन् ध्येन चेत् स ये कुर्वन्ति बोधानं साधवो दुस्तजासुभिः सत्यं शिवि प्रबुद्धयः वो विकल्पो धनादिषु हैरियं भुवज ब्रह्मन् दैत्येन्द्र अनिवर्तिभिः लोको देशां कालो अकृशिल्लोकान् न यशो अधिगतं भुवि सुलभा यदि विप्रशे ह्यनिवृत्तस्तनुत्यजः न तथा तीर्थ आयादे सत्यया ये धनुत्यजः मनस्विन कारणिकस्य शोभनं यदत्तिकामोपनयेन दुर्गतिः कुतः ब्रह्मविदां भवातृषां ततो वडोरस्य तदामि वाञ्छितं यजन्ति यज्ञकृतिभिर्यमातृता भवन्त आम्नाय विधानकोविदाः स एष विष्णुर्वरदो अस्तु वा परो दास्याम् अमुष्मि श्रीमीप्सितं मुने यद्यपसौ अधर्मेण मां बध्नीयात् अनागसमं तथाप्यनं न संशिष्ये वेदं ब्रह्मधनं ऋगम् एष भावोत्तमश्लोको न जिहासति यत् यशः हत्वा मैनां हरेद्युत्ते सयीदनिहतो मया श्रीशुवाच एवम् अश्वत्थितं शिष्यम् अनादेशकरं गुरुः शशापदैव प्रहितः सत्यसन्तमनस्विनं दृढं पण्डितमान् यज्ञः स्तप्तो अस्यस्मत्तु कुपेक्षया मच्चासनादिगतो यस्त्वम् अचिरात् भ्रश्यसे श्रियः एवं शब्दस्वगुरुणा सत्यान्न महान् वामनाय तथा वेनम् अच्युत्वदकपूर्वकं विन्ध्यावलिस्तथा आहत्य पत्नीचालकमालिनी आनन्द्य कलशं हैमम् अवनिजन्यवां मृदम अजमान स्वयं तस्य श्रीमत्पादयुगं मुदा अवनिज आवहन्मुत्ने तदपो विश्वपावनी तदा सुरेन्द्रं दिविदेवता गणगन्धर्व विद्याधरसिद्धचारणः तत्कर्म सर्वे अभिगृह्णन्त आजपं प्रसूनवर्षे बभृशुर्मुदान्वितः नेदुर्मुहूर्तन्तुभय सहस्रशो गन्धर्व किंपुरुष किन्नरा जगुः मनस्विनानेन कृतं सुदुष्करं विद्वा नदात् यत् रिपुवे जगत्त्रयम् त्रिविक्रमावतारं तत्पावनं रूपम् अवर्तताद्भुतं हरेरणन्दस्य गुणत्रयात्मकं भूकं दिशो तौर्विवरा पयोदयस्दिजं देव ऋषियोः यदा सदा आय बलिस्तस्य महाविदेः सहत्विकाचार्य सदस्य यदत् ददर्श विस्मं त्रिगुणं गुणात्मके भूतेन्द्रिय अत्तासय जीवयुक्तं रमा
रसामष्टांग्री दले अदर्बादयोर्महिं महित्रान् पुरुषस्य चङ्कयोः पतत्रिणो जाननि विश्वमूर्तिर्भूरोर्गणममातरम् इंद्रसेनः सन्ध्यां विभुर्भाससि मुख्याक्षत्र प्रजापतिञ्चगणे आत्ममुख्यान् नाभ्यां नभः कुक्षिष सप्त सिन्धुर्मुरुक्रमस्योरस्य सक्षमालां प्रत्यङ्गधर्मं स्तनयोर्मुरारिरुदं च सत्यं च मनस्य दन्तं श्रियं च वक्षस्य अरविन्दहस्तं खण्डे च सामान्य समस्तरेवान् इन्द्रप्रधानान् अमरान् वदे भुजेषु तत्कर्णयो खगभो जौष्टमूर्तिः केशेषु मेघन स्वसनं नासिकायाम् अक्ष्णश्च सूर्यं वदने च वक्ष्णिं च सन्तं च रसे जलेशं भ्रुवो निषेधं च विधिं च पक्ष्मसु अहस्य रात्रं च परस्य पुंसो मन्यं ललाडे अदर एव लोभं स्वस्य च कामं नृपयरेतस्वम्बः पृष्ठत्वधर्मं क्रमणेषु व्यक्तिं सायासु मृत्युं हसितं च मायाम् हसिते च मायां तनोरिह्यश्वसति जादयश्च अधिश्च नाडेषु चलानगेषु वृत्ता भजन्ते खणान् ऋषिंश्च प्राणेषु गात्रस्तरजङ्गमाणे सर्वाणि भूतानि तदर्श वीरः सर्वात्मनि इदं भुवनं निरीक्ष्य सर्वासुर खस्मलमापुरङ्ग सुदर्शनं चक्रमसख्य तेजो धनुश्च सर्गं स्तनयित्वघोषं पर्जन्यघोषो जलज पाञ्चजन्यः कर्मो कौमोदिकीं विष्णुगदा तरस्विनी विद्याधरासि सदचन्द्रयुक्त स्तूणत्वमापक्षय सायकौ च सुनन्तमुख्य उबुधस्तुरेशं पार्श्वदमुख्य सहलोकपालः पुरत्किरीटाङ्कदमीनकुण्डलत् श्रीवत्सरत्नोत्तममेखलां परिः मधुव्रतशक् वनमालया वृतौ रजराजन् भगवान् गुरुक्रमः श्रीं पदैकेन बलैर्विचक्रमे नभ शरीरेण दिशश्च बाहुभिः पदं तदीयं क्रमदस्त्रिविष्टवं नवे तदीयाय तदीयमन्भवे गुरुक्रमस्य उपर्युपर्यतो महर्जनाभ्यं तमस परं गतः श्री हरि नमः शर्मिणः गोविंद गोविंद अधेयविंशत्यः श्रीशुवाच सत्यं समीक्षाब्ज बभो न हेन्तुभिः अधस्वदामत्युदिराद्वृतो अब्जय अभ्यगात् मरुच्यमिश्रा ऋषियो बृहत्प्रदाः सनन्तनात्य नरदेव योगिनः वेदोपवेद नियमान् विदा यमास्तर्केदिहा साङ्कपुराणसंवेदा ये चापरे योग समीरदीपित ज्ञानाप्तिना तन्दितकल्मकल्मषा भवन्तिरे यत् स्मरणानुभावतः स्वायम्भुवन् धाम गदा अगर्मगम अदाङ्ग्रगे प्रणमिदाय विष्णोरुपाहरत्वभव अर्पणोदकम समर्च्य भक्त्याप्य गृणात् शुचिश्रवः यन्नापि भङ्गेरुह सम्भव स्वयं साधु कमण्डल जलं तत्वरुक्रमस्य पादा वने जन पवित्रतया नरेन्द्र स्वदुन्यभूमन् स्वदुन्यभून् नभसि सा वदति निमाष्टि रोहत् स्वदुन्यभून् नभसि सा वदति निमाष्टि बृहत्रियं भगवत विशदेव गतिः ब्रह्मादयलोहनाथः स्मनादाय समातुतः साणग बलिमाजुः संक्षिप्त आत्मविभूतये दोये समर्पणः स्रग्भिः दिव्यागन्धानलेपनः धूपदीभिः सुरभिर्लाजाक्षद बलाङ्गुरैः स्तवनजयशब्दश्च साध्यमहिमाङ्गितैः प्रत्यवादित्यगीतश्च सङ्कृतन्ते निष्कणैः राम भवान् रक्षराजस्तु बेरे शब्दैर्मनोजवः हृयं दक्ष सर्वासु महोत्सवम् अघोषयत् महिं सर्वं कृतं दृष्ट्वा त्रिपव्याजयाञ्चया ओजस्वुः ओजुः स्वभद्रसरा दीक्षितस्य अत्यवसितः नम अयं ब्रह्म बन्धुर् विष्णुर्माया विनाम्बरे तजुरूपे प्रतिच्छन्नो देवकार्यं चिकीर्षति अनन्ययाचमानेन शत्रुणा बहुबडुरूपिणा सर्वस्वं हृदं पर्जन्यस्तदण्डस्य बर्हिषि सत्यव्रतस्य सततं दीक्षितस्य निर्विशेषतः नादतं भाषितं सख्यं ब्राह्मण्यस्य दयावतः तस्मादस्य वदो धर्मपत्तुः शुश्रूषणं च नः इत्यायुधानि जगरुर्बलेरनुचरासुराः ते सर्वे वामनं हन्तं सोढभट्टिष्ठपाणयः अनेच्छुतो बलेरजन प्रात्रवत् जगज्जातमन्यवः ताडवित्रवदो दृष्ट्वा दितिचाणीकपान् नृप रहस्यानुचरा विष्णोः प्रत्यषेदन् उदायुधः नंद सुनंताद जयो विजय प्रबलो बलः सुमद कुमुदक्षश्च विश्वक्सेन पदत्रिराट्टे जयंत सुदेवश्च पुष्पदन्ताद सात्वतः सर्वे नागायुध प्राणाश्चमुं ते जक्नुरासुरीं हन्यमानान् स्वगान् दृष्टः पुरुषान्
अनुचरैर्बलिः पारयामास संवृत्तान् काव्य सापम् अनुस्मरन् एव प्रसिद्ध हे राहो हे नेमे सूर्यता श्रूयतां वरवचः मायुत्यद निवर्तत्वं ननः कालो अयमत्कृत् जगत्प्रभु सर्वभूतानां सुखदुःखोपपत्तये तं नादिवर्त्येदं दैत्यः पौरुषैर्ईश्वरः पुमान् यो न बपाय प्रावासित् अपमाय दिवौगसां स एव भगवानत्यवर्तते तद्विपर्ययं वरणः सचिवे बुद्ध्या दुर्गैर्मन्त्रौषधादिभिः सामादिभिरुपायश्च कालं नात्यदि वै जनः भवद्भिर्निर्जिता हेदे बहुषु अनुचरा हरेः दैवेन तिष्ठ एवात्य युधिजत्वा वदन्ति नः वेदान् वयं विजयश्यामः यदि दैवं प्रसिद्धति तस्मात् कालं प्रतीक्षत्वं यो नो अर्थत्वाय कल्पते श्रीशुकुवाच प्रत्युनिगदितं श्रुत्वा दैत्यदानवयोधवः रासां निविविशो राजन् विष्णुपार्षद उदाडिताः आददाक्षसुदक्षार्थ विराट प्रभु चिकीर्षितं भवन्तवरान्वार्णहि पाशे बलिम सौत्य अहनिकृतौ आहागारो महानसितिरोधस्यः सर्वतो दिशम् वक्ष्यमाणे असुरवधौ विष्णुना प्रभु विष्णुना तम्बारणि पाशिर्भगवानाः वामनः नष्टश्रियं सदा प्रत्यम् उदारय ससंरभः पदानि त्रीणि दत्तानि हि भूमिर्मह्यं त्वयासुर त्वाप्यं ग्रन्थमहि स्वाद्वा तृतीयम् उपकल्पय यावत् दवत्यसौ गोविन् यावदिन्तुः सहोडिभिः यावत् वर्षति पर्जन्यस्तावदि भूर्यं तव पदैकेन मया क्रान्तो भूर्लोकं दिशस्तनोः सर्लोकस्ते तृतीयेन पश्यतस्ते स्वमात्मना प्रदर्शितं मदादस्ते निरयवासयिष्यते विशुद्धम निरयं तस्मात् गुरुणा चाणुमोदितः मृत मनोरथस्तस्य दूरे स्वर्गः पतत्यतः प्रदर्शितस्यादानेन विवातिनं विप्रडम्बते विप्रडप्त ददामीति त्वयाहं चाट्यमानिना तत्कलिकफलमभुङ्क्ष्व नरियं कदिचित् समाः श्री हरे नमः शरणं शरणं गोपिकार्जुन गोविन्द गोविन्द अदत्वाविंशत्यः शिशुवाच एवं प्रकृतो राजन् बलिर्भगवदासुरः विद्यमान अप्यभिन्नात्मा प्रत्याह विक्लवं वचः बलिर्वाच यत्युत्तमस्पृह भवान् सममे ऋतं वचः जलिकं सर्वज्ञ मन्यते खलुं यऋतं तन्न भवेत् प्रणं पणं पदं सदीयं कुरु कृष्णि मे निजं विभिन्नहं निर्यात् पदच्युतो न पाशपन्थात् व्यसनात् दुरत्ययात् नैवात् वृक्षात् भवदो विनिग्रहात् असाधुवादात् वृषमुत्त्यजे यदा कंसश्लाघ्यतमं वन्दे दण्डमर्कत्तमर्पितं न यं न माता पिता प्रादा सूर्दश्चादि सन्ति तं नूनम् असुराणं नः पारोक्ष्य परमो गुरुः यो न अनेकमदान्तानां विप्रंसं चक्षुरादिशक्ति अस्मिन् वैरणपन्थेन रूढेन विबुधेतराः बहवो लेबरे सिद्धिं व्यामोहैकान्तयोगिनः तेन अहं गृहीतो अस्मि पवदभूरिकर्मणः भक्तसवारणे पासे नादिव्रेडे न चव्यते पितामहो मे भवदीय सम्मतः प्रसादाविष्कृत साधुवादः भवद्विवक्षेण विचित्रवैशसं सम्प्रापितस्तत्परम स्ववित्रां किमात्मनानेन जहादियो अन्ततः किं रिक्तहरिः स्वजनाख्य तस्यभिः किं दायय किं जाय संस्कृति हेतुबोधिका मत्यस्य गेहिः किमिह यशोव्ययः युक्तं सदस्यत्य पितामहो महानहादबोध भवदपादपद्मं ध्रुवं प्रभेदे ह्यबुधोपयं जनात् भेदः स्वपक्ष श्रवणस्य सत्तमः अदाहमप्यात्मं ध्रुवस्तवान्तिकं दैवेन निधप्रसनं त्याजितश्रीः इदं कृतान्तान्तिकं वर्ति जीवितं यदा ध्रुवं सप्तमदिर्न बुध्यते श्रीशुकुवाच तस्य तं भाषमाणस्य प्रह्लादो भगवत्प्रियः आजघाम गुरुश्रेष्ठराहपतिरिवत्तः तमेन्द्रसेनस्य पितामहं श्रियः वरा विराजमानं नलिनाय दक्षिणं प्राप्तं पुषङ्गाम्बरम् अञ्जनत्विषं प्रलम्बबाहं सबकं समीक्षतः तस्मै बलिर्वारण पार्श्वयन्त्रतः समर्पणं न बचहार पूर्ववत् प्रणाममूर्तासु विलोललोचनाः सव्रीडनीचीनमुखो बभूवः सदत्र हासीनम् उदीक्ष्य सत्पदिम सुनन्तनन्ता त्यानगैर् उपासितम् उपेत्य भूमौ शिरसा महामना ननाममुत्ना पुलगाश्व विक्लवः प्रहदवाच त्वयैव दत्तं पदमैन्द्रमुर्जितं कृतं तदेव शोभनं मन्ये महानस्य कृतो धनुः विप्रं सुतो यच्छय आत्ममोहनात् यया हि विद्वानपि मुह्यते यतस्तत् क्यो विशिष्टे अधिमात्मनो यदा तस्मै नमस्ते जगदीश्वराय वै नारायणाय अखिललोकसाक्षिणे श्रीशुकुवाच अस्यानुसन्पदो राजन् प्रह्लादस्य कृताञ्जलिः हिरण्यगर्भ भगवान् उवाच मधुसूदनं भर्तं वीक्ष पदिं सत्य तत्पत्नीभयविह्वलः प्राञ्जलिः प्रणतोपेन्द्रम् अभाषे अवाङ्गी
विंध्यावलिर्वाच क्रीडात्तम् आत्मनः इदं जगत् कृतं ते साम्यं तत्र कुर्यो अबलियेष कुर्युः कथो प्रभस्तव किमस्यात् आवहन्ते त्यक्तक्रियस्तत् अवलोपित कर्तृवादाः ब्रह्मवाच बोधभावन बोधेश देवदेव जहन्मय मुञ्चैनं हृद सर्वस्वं नायमर्हति निग्रहं कृष्ण दे अनेन तत्तभोर्लोक कर्माजिताश्च ये निवेदितं च सर्वस्वम् आत्मविक्लवया विधियम् यत्पादयो अश्रद्धिः शरणं प्रदाय उदूर्वाङ्गुरे रवि विदाय सदिं सपर्याम् अत्युत्तमं पदिमसौ भजते त्रिलोकिम दास्वान् अविक्लवमणः कथमात्तिमुच्येत् श्रीभगवानुवाच ब्रह्मन् व्यमण कृष्णामि तत्त्वसो पितुनव्यहं यन्मदपुरुषस्तप्तो लोहं मां चापमुञ्जते यदा कदाचित् जीवात्मः संसरणनिचकर्मभिः प्राणायोनिष्वानिष्वायम पौरुषं गतिमावृजेत् जन्म कर्म वयोरूपविद्यैश्वर्यधनादिभिः यत्यस्य न भवेत् स्तम्भं तत्रायं मदनुग्रहमाणस्तम्भनिमित्तानं जन्मादीनां समन्ततः सर्वश्रेय प्रदीपानं हन्तमुन्य मुख्येन मत्परः येष दानवदैत्यानामक्रणिः कीर्तिवर्तनः अजिषत्ताजयां मायां सीतन्न भिन्न मुह्यते क्षीणरक्तच्युतः स्थानत्र क्षिप्तः पतश्च शत्रुभिः न्यादिभिश्च परित्यक्तो यादनाम् अनुयापितः पुराणवत्सद सप्तः जहौ सत्यं न सुव्रतः सलिरुक्तो मया धर्मो नायं त्यजति सत्यवाक् येष मे प्रापितस्थानं दुष्प्रापम् अमरिरवे सावर्णिरन्तरास्यायं भविदेन्द्रो महामदाश्रयः तावत् सुतरमध्यस्तां विश्वकर्म विनिर्मितम् यन्नादयो व्याधयश्च क्लमस्तन्त्रा पराभवः नवसर्गा निवसतम सम्भवन्ति सममेक्षया इन्द्रसेन महाराज या हिवो पत्रमस्तु ते सुतलं स्वर्गिभिः प्रात्यं न्यादिभिः परिवारितः नत्वम् अभिभविष्यन्ति लोकेशः कुमुदा पदे त्वच्चासनादिका न दैत्यां चक्रं मे सुदेष्यति रक्षस्य सर्वदाहं त्वां चाणुकं सपरिच्छदं सदा सन्निहितं वीर तत्रमं दक्षत भवन् तत्र दानवदैत्यानं सङ्गद्ये भाव आसुरः दृष्ट्वा मदनुभावं वै सत्यकुन्दो विनक्ष्यति श्रीहरिनमः शङ्करः कविगाजमस्मो गोविन्द गोविन्द आदत्रयं सद्यः श्रीशुवाच युक्तियुक्तवन्तं पुरुषं परादनं महानुभाव अखिलसाधुसम्मतः भक्ताञ्जलि बाष्पकला कुलेक्षणो भक्त्योद्गलो तत्कथया गिराब्रवीत् मणिर्वाच अहो प्रणामाय कृत समुद्यमः प्रपन्न भक्तार्थ विद्यो विदौ समाहितः व्यल्लोह बालिस्तत् अनुग्रह अमरे अळुप्तपूर्व अवसदे असुरे अर्पितः शिशुवाच इत्युक्तः हरिमाणं य ब्रह्माणं सबवं ततः पिपेश सुतरं प्रीतः बलिर्मुक्त सहासुरैः एवमिन्द्राय भगवान् प्रत्यानीय प्रतिविष्टं पूरयित्वादिते कामम् आशासत् सकलं जगत् लब्ध प्रसाद निर्मुक्तं पौत्रं वंशतरं बलिं निशाम्य भक्तिप्रवणः प्रसाद इदमब्रवीत् प्रसादवाच नेमं विरञ्च लभते प्रसादं न शेद्न सर्व किमुदा भरेदे यन्नो असुराणामसि दुर्गबालो विश्वाभिवन्त्यैरवि वन्दिताङ्कृभिः यत्पादपद्मम् अहरन्त निषेवणेन ब्रह्मादयो शरणदास्नुपदे विबोधिः कस्मात् वयं कुसुदयः कलयो नयस्ते दाक्षिण्य दृष्टि पदवीं भवत प्रदीदाः यत्तन्दवे हितमहो आमिदयोग माया लीला विशिष्ट भवनस्य विशारदस्य सर्वात्मनः समतुष विषम स्वभावः भक्तप्रिय यदसि कल्पदर स्वभावः श्रीभगवानुवाच वत्स प्रसादपत्रन्ते प्रयाहि सुतलालयं मोदमान स्वगोत्रेण न्यादिनं सुखमावह नित्यं द्रष्टासि मां तत्र कदा वाणीम् अवस्थितं मद्दर्शनं महाह्लाद त्वस्तकर्म विनिबन्धनः शिशुवाच आज्ञां बहुवदराजन् प्रह्लादो बलिना सह वाणीमित्यामल प्रज्ञो मूर्त्यादाय उदाञ्जलिः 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 रूट
சரி, ஃபர்ஸ்ட் வந்து படிக்கலாம் அந்த அத்தியாயம் 13வது அத்தியாயம் 23வது அத்தியாயம் படிக்கலாம். अथ शेषगोवाच इत्युक्तवन्तं पुरुषं पुरातनं महानुभाव अखिल साधु संवदः पतञ्जलि बाष्पकलाकुलेक्षणो भक्त्युत्कलो गद्गदिगाविग्रहप्रवृत् पडिर्वाच अहो प्रणामाय कृतसमुद्यमः प्रपन्नभक्तविदौ समाहितः यल्लोकपालिस्तत् अणुगृहो अमरे अणुक्तपूर्व अपसते असुरे अर्पितः. शेषगोवाच इत्युक्त्वा हरिमाणं ब्रह्माणं सबवं ततः विवेशशुक्लं प्रेतः बलिर्मुक्तः सहासुरैः एवमिन्द्राय भगवान् प्रत्यानीय श्रीविष्णवं पूरयित्वादिदेहे कामम् आशासत् सकलं जगत् लब्धप्रसादं निर्मुक्तम् पौत्रवंशतरं बलिं यशाम्य भक्तिप्रवणः प्रसाद इदमब्रवीत्. प्रसादवाच नैमविरच्चलपदे प्रसादं न श्रीर्न सर्वकुमुदा भरेदे यन्नो असुराणामसि दुर्गबालो विश्वाभिवन्त्यैरभि वन्दिताङ्घ्रिः यत्पादपद्मम् अहरन्त निषेवनेन ब्रह्मादय शरणद अश्नुवदे विभूतिः कस्मत्वयं कुसृदयः कलयो नयस्ते दाक्षिण्यदृष्टिपदवीं भवत प्रणीताः. चित्रं दवेहितमहो अमितयोः माया लीलाविशिष्टभुवनस्य विशारदस्य सर्वात्मनः समतुष विषमस्वभावो अशमस्वभावभक्तिप्रिय यदसि कल्पतरुस्वभावः. श्रीभगवानुवाच वत्सप्रसादपत्रं ते प्रियाहि सुतलालयं मोदमानस्वभोत्रनन्यादिनं सुगमावह नित्यं दृष्टासि मां तत्रः कथापाणिम् अवस्थितं मद्दर्शनमहक्लाद हस्तकर्म निबन्धनः. श्रीशुवाच आज्ञां भगवतो राजन् प्रसादो बलिना सह वाडिमिति अमलप्रज्ञो मुज्ञादाय कृताञ्जलिः परिक्रम्य आदिपुरुषं सर्वासुरचमोपतिः प्रणतस्तत्तग्नज्ञातः प्रविवेश महाबलम् अधः वसुनसं राजन् हरिनारायणो अन्तिके आसीनं ऋत्विजं मध्ये सदसि ब्रह्मवादिनां ब्रह्मन् सन्तनु शिष्यस्य कर्मचित्रं वितन्पतः यत्तत् कर्मसु वैषम्यं ब्रह्मदुष्टं समं भवेत्. शुक्रोवाच कुतस्तत्कर्म वैषम्यं यस्य कर्मेश्वरो भवान् यज्ञस्य यज्ञपुरुषः सर्वभावेन पूजितः मन्त्रदस्तन्ततश्चित्रं देशकालास्कवस्तुतः सर्वं करोति निश्चित्रं नाम संकीर्तनं तव राम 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 नाम संकीर्तनं तव तदापि वदतो भवन् करिष्यामि अनुशासनम् एतच्छैर्य परं पुंसां यत् तवाज्ञा अनुपालनं. शेषुवाच अभिनन्त्य हरेराज्ञां कुशना भगवानिति यज्ञक्षत्रं समादत्त बलिर्विप्रशिभिः सह एवं बलिर्महीं राजन् वीक्षित्वा वामनो हरिः तदो प्रात्रे महेन्द्राय दिवं यत् परे प्रथम प्रजापतिपतिर्ब्रह्मा देवर्षि पितृभूमिभिः दक्षपुत्र अंगिरो मुख्यः कुमारेण भवेन च. काश्यपस्सादिदेः व्यत्यः सर्वभूतभवाय च लोहानं लोकपालानम् अकरोत् वामनं पदिं वेदानां सर्वदेवानां धर्मस्य यशसः श्रियः मङ्गलानां व्रतानां च कल्पं स्वर्गापवर्गयोः भवेन्तं कल्पयान् चक्रे पदिं सर्वविभूतये तदा सर्वाणि भूतानि वृषं मुदिरे नृपः ततस्तेन्द्र परस्कृत्य देवयानेन वामनं लोकपाले दिवं निन्द्य ब्रह्मणा चानुमोदितः प्राप्य त्रिभुवनं चन्द्र उपेन्द्रपुजपालितः. श्रिया परमया दुष्टो मुमुदे गतसात्वसः ब्रह्म सर्वकुमारश्च भृग्वात्या मणिये नृप इतर सर्वभूतानि सिद्धा वैमानिका आश्चर्ये सुमहत्कर्म तत्विष्ण गायन्त परमाद्भुतं दृष्ण्यानि स्वानिते जग्मुर आदितिं च ससंसरे सर्वमेतन्मया आख्यातं भवतः फलनन्तन गुरुक्रमस्य चरितं स्तोत्राणाम् अहमोचनं परं महिम्न गुरुविक्रमदो गुरुणानो य पार्थिवाणि विममे स रथं च मध्यः किं जायमाण उदजात उपैति मत्य किं जायमाण उदजात उपैति मत्य इत्यहम् अन्तर्कृषिः पुरुषस्य यस्य एदं देवदेवस्य हरिरद्भुतकर्मणः अवताराणि चरितं शृण्वन् यादि परां गतिं क्रियमाणे कर्मणि इदं दैवं पितृयाद अधमानुषे यत्र यत्राणि कीर्त्येत तत्र देशां स्फुर्दं विदुः. श्रीमद्बाहुरी महापुराणे पारमहंस्य संहितायाम् अष्टमस्कन्धे वामन अवतारचरिते त्रयोविंश अध्यायः. शरणं त्रिविक्रम अवतार சொல்லணும் वामन अवतार சரிதே त्रयोविंश अध्यायः. शरणं गोविंद गोविंद जय जानिकांत स्वामी जय राम राम. அடுத்தது மத்ஸ்ய அவதாரம் ஒரே அத்தியாயம். அப்புறம் கொஞ்சம் ரெஸ்ட் எடுக்கலாம்.
चतुर् सद्यय राजवचन भगवन् शोधमिच्छामि हरिरद्भुतकर्मणः अपदार कथाम् अत्य माया मत्स्य विडम्बनम यदत्त मददात् रूपं मात्स्यं लोहजुगुप्सुदं तम प्रकृति दुर्मशं कर्मकृस्त यवेश्वरः यदन्न भगवन् सर्वं यदावत् वक्तुमर्हसि उत्तमश्लोकचरितं सर्वलोकसुखावहं सुदवाच इत्युक्त विष्णुरादेन भगवान् बादरायणः हि उवाच चरितं विष्णु मत्स्यरूपेण यत् कृतं शिशुवाच गोविप्रसुरसाधूनां श्रीशुगोवाच गोविप्रसुरसाधूनां छन्दसामविचस्वरः दक्षामिच्छं स्तनुर्दत्ते धर्मस्यातस्य चैव हि वचावचे शुभोदेशे चरन् वायुरिवेश्वरः न चावशत्वं भजते निर्गुणात्मात् विद्यो पुनः आसीत् अदितकल्पान्ते ब्राह्मो नैमित्तिको लयः समुद्रोपप्लुतास्तत्र लोकः बोरादयोन्तपः कारेण आसदनित्रस्य तादृशशयीशोर बलि महोदनुश्रुतं देवान् हयग्रीव अन्तिके आहरत् ज्ञात्वा दानवेन्द्रस्य हयग्रीवस्य च श्रितं ददार सबलीरूपं भगवान् हरिरेश्वरः तत्र राजर्षि कश्चिन्नाम्ना सत्यव्रतो महान् नारायणपरो अदप्यत् तपत्स सलिलासनः यो असौ अस्मिन् महाकल्पे तनयस्य विवस्वतः सात्तते विधिख्यातः मनुत्वे हरिणार्पितः जय गदा कृतमालायां पूर्वदो जलदर्पणम् सत्यांचल उदके काचित् सबर्ये खाप्यपत्यत काचित् सबर्ये खाप्यपत्यत सत्यव्रतः अंजलिगतां सह द्वयेन भारतः वत्ससज्ज नदी द्वये शबरीन्द्रविडेश्वरः तमः साधिकरणं महाकारुणिकं प्रभं यादप्यनादिकादिभ्यः देनां मम देन वत्सल कथं विसृज्यसे राजन् वेदामस्मिन् सरिज्जले तमात्मनो अनुग्रहात्तं वेद्यः मत्स्यबबुद्धरम् अजानन रक्षणार्थाय शबर्या स मनोदते तस्य तेन तरं वाक्यमाश्रित्य स महीपतिः हरसाप्सु निधायैनां तयोर्निन्द्य आश्रमं साधु तत्रैकरात्रेण वर्तमानो कमण्डलो हरत्व आत्मा अवकाशं वा इदमह महीपतिम् अहं कमण्डलो अस्मिन् कृच्छम् अस्तमिहोत्सहे कल्पयौख सुविपुलम यत्राहं निवसे सुखम स येनम् तदा आदाय न्यादत् औदञ्चाणोदके न्यदत् औद अंचनोदके न्यदादौत् अंचनोदके तत्र श्रुत्वा मुहूर्तेन हस्तत्रयम् अवर्तत नमयेद तलं राजन् सुगं वस्तु मुदञ्चनं प्रदेहि पदं मह्यं यत् त्वाहं शरणं गतः तत् आदाय सा रक्षा क्षिप्तराजन् सरोवरे पदावृत्त्यात्मना स्वयं महामेन अन्ववर्तते नैदन्मे स्वस्तये राजन् उदगम सरलौकसः निदेहि रक्षायोगिनः हृदे माम् अविदासिनी एतत् स्व अणयन्मत्स्यम तत्राविदासिनी जलाशये संविदन्तम समुद्रे प्राक्षिपत्यशं क्षिप्यमाणस्तमाहेदं विह मां महरादयः अदिबलावीरः मां नेहोत्सष्टुमर्हसि एवं मोहितस्तेन कवतः वल्कुपारदिं तमः को भवान् अस्मान् मत्स्यरूपेण मोहयन् नैव व्यज्य जलचरो पृष्ट अस्माभिः श्रुतो अभिच य भवान् योजना सतौ मह्नाभिव्यानसे सरः नूनं तं भगवान् साक्षात् हरिर्नारायणो अव्ययः साक्षात् हरिनारायणो अव्ययः अनुग्रहाय बोधनं तस्य रूपं जलोगसं नमस्ते पुरुषस्य स्थित्युत्पत्त्याप्ययेश्वर भक्तानां न प्रपन्नानां मुख्योख्यात्मा गतिर्विभोः सर्वलीलावतारस्ते बोधनं बोधिहेतवः दातुमिच्छं यदो रूपं यदत्तं भवदातुदं नदे अरविन्दाक्ष पदोपसर्पणं वृषा भवेत् सर्वसुहृत् प्रियात्मनः यदेतरेषां पृथकात्मनां सताम् पृथकात्मनां सतामदितृशो
यत् वपुरात्पदं हि नः शिशुवाच इति ब्रह्माणं प्रतिम जगत्पतिः सत्यव्रतं मत्स्य बभुर्युगक्षये यत् काम प्रलयार्णवे अब्रवीत् चिकित्सुरेखान्त जनप्रियप्रियम श्री भगवानुवाच सप्तमे अत्यता अत्यनत्वोत्तम अवोत्तम अहं एतत् अरिन्तम निमंशत्य अप्ययां बोधौ त्रैलोक्यम भूर्भुवादिकम त्रैलोक्यम लीयमाणायम समन्ताम्बसि वै तदा श्री भगवानुवाच सप्तमे अत्यतनात्वोत्तम अहन्येतत् अरिन्तम निमंशत्य अप्ययां बोधौ त्रैलोक्यम पूर्ववादिकम त्रैलोक्यम लीयमाणायम सर्वत्ताम्बसि वै तदा उपस्थास्यति न काचित् विशालत्वं मयेरिता त्वं तावदोषधि सर्वः वेचान्विच्छा वचानिच्च सप्तर्षे परिवृतः सर्वसत्त्वब्रह्मितः आरुह्य बृहदिं नामं विचरिष्यस्य अविक्लवः एकर्णवे निरालोके ऋषिणां एव च वर्चसा तोदूयमानं तां नामं समीरेण बलीयसा उपस्थितस्य मे शृङ्गेः बिभर्तिः महाहिना अहं त्वां ऋषिभिः साकं सहा नावम् उदन्वति विकर्षन् विचरिष्यामि यावत् ब्राह्मि निशा प्रभो मदीयं महिमानं च परं ब्रह्मेति सप्तितं वेत्स्यानुगृहीतं मे सम्प्रश्नैर्विवृतं श्रुति युक्तमादिश्य राजनं हरिरन्दरति यद स अन्वपक्षतं कालं द्विजं ऋषिकेश आदिशत् आश्चर्यत् तल्पान् प्राकुलान् राजऋषि प्राकुदमुखः प्रशसाद हरे पादौ चिन्तयन् मत्स्यरूपिणः तद समुद्रवृत्तेलः सर्वतः प्लावयन् महिं वर्तमान महामेघवर्षद्भिः समुद्रस्यते ध्यायन् बहुधा देशं तदृश नाममाहतान् तामारुरोह विप्रेन्द्र आदाय औषधि वीरदः तमोचन्मणयः प्रेदा राजन् ध्यायस्व केशवं सवेन सङ्गड तस्मात् अभितो संविधास्यते सो अनित्यादस्तदो तादरासन् महार्णवे एकशृङ्गधरो मत्स्य हैमो नीतयोजनः निवत्य नाम तत्शृङ्गे यदोक्त हरिणापुरा परत्रेणाहिना दुष्टस्तुष्टाव मधुसूदनम् अजवाच अनत्यभित्यो हतात्मसंविदः तन्मूल संसार परिश्रमातुरः यदृच्छेहोपसुधा यमाप्नुयुर्विमुक्तितो न परमो मूलभवान् जन अबुध अयम यजकर्म बंधन सुखेच्छय कर्म समीक्षते असुगम यत्सेवयतं विदुनोत्य सन्मतिं ग्रन्थं स विन्त्यात् तृतीयं स नो गुरुः यत्सेवय अग्निरिव पुत्रदोदनं पुमान् विजह्यात्मलमात्म विजह्यान् मलमात्मनस्तमः वजेदवर्णं निजमेष स अव्ययः भूयात् स एष परमो गुरुर्गुरुः न यत् प्रसादायुध बाहुलेश मन्यच्च देव गुरवो जना स्वयं कर्तुं समेधः प्रभवन्ति पुंसस्तमीश्वरं त्वां शरणं प्रपद्ये अचक्षुरन्तस्य यदा क्रनीकृतस्तदा जनस्याभिदुषो अबुधो गुरुः त्वमर्कदृक् सर्वतृषां समीक्षणो वृतो गुरुर्नः स्वगतिम पुपोत्सदाम जनस्यादिशते असतिं गद्मतिम् असतिमतिं या प्रवद्यत दुरत्ययं तमः त्वं तु अव्ययं ज्ञानम् अमोघमञ्जसा प्रवद्यते येन जनो निजं पदं तं सर्वलोकस्य सुहृत् प्रियेश्वरः ह्यात्मा पुनर्ज्ञानम् अभीष्टसिद्धिः तदा विलोहन् भवन्तमन्दति जानादिसन्तं हृदि भक्तकामः तं त्वामहं देववरं वरेण्यं प्रपद्य ईशं प्रतिबोधनाय चिन्त्यात् अत्यदीपैर्बहवन् वचोभिर्गन्तिन् हृदयान् विवृणु स्वमोघः श्रीशुवाच इत्युक्तवन्तं द्रौपदीं भगवान् आदिपुरुषः मत्स्यरूपी महाबोधो विहृस्तत्वमब्रवीत् पुराणसंहितां दिव्यां साङ्ख्ययोः क्रियापतिं सत्यव्रतस्य राजर्षि आत्मगुह्यम् अशेषतः असृषित् ऋषिभिः साकम् आत्मतत्त्वम् अमं असंशयं नाभ्यासीनो भगवता प्रोक्तं ब्रह्म सनातनम् अदितप्रलयापाय उत्थिताय स वेदसे आत्मासुरं हयग्रीवं वेदान् प्रत्याहरत् हरिः सद् सत्यव्रतराजः ज्ञानविज्ञानसंयुतः विष्णुः प्रसादात् कल्पास्मिन् आसीत् वैवस्वतो मनुः सत्यव्रतस्य राजस्य मायामत्स्यस्य सार्गणः सम्पादमहदाख्यानं श्रुत्वा मुच्येत किल्बिषात् अवतारो हरये
हरियो अयम कीर्तयत् अन्वहं नरः संकल्पस्तस्य सिद्ध्यन्ते स यादि संकल्पस्तस्य अवतारो हरे जो अयम कीर्तयत् अन्वहं नरः संकल्पस्तस्य सिद्ध्यन्ते स यादि परमं गतिम् प्रलयपयसिताद् सुप्तशक्तिर्मुखेभ्यः श्रुतिगणम् अवनीतं प्रत्युपादत्त हत्वा त्रिदिजम् अहतयत् यो ब्रह्म सत्यव्रतानाम् अमहम् अखिलहेतुं जिह्ममीनं अतोऽस्मि। श्रीमद्भागवते महापुराणे अष्टादशसहस्र परमहंस संहितायाम् अष्टमस्कन्धे मत्स्यावतार चरितानुवर्णनं नाम चतुर्विंशत्ययः इति अष्टमस्कन्धः समाप्तः। हरिः ओं तत्सत्। श्री हरे नमः श्री हरे नमः। गोपिका जीवन स्मरण गोविंद गोविंद। जय जानिकांत स्मरण जय जय राम राम। थोड़ा வந்து எட்டாம் ஸ்கந்தம் பூர்த்தி ஆகிடுது. கொஞ்சம் ரிலாக்ஸ் பண்ணி அப்புறம் பாராயணம் பண்ணுவோம். ராம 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 ராம. அப்புறம் 9ஆம் ஸ்கந்தம் பாராயணம் பண்ணுவோம். சித்தாபதே ராம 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 राम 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 राम। श्री राम संगीत की जय, श्रीमद् भागवत भगवान की जय, सौर की जय, श्री स्वामी की जय, की जय। राम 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 राम।